ఓం శ్రీమాత్రే నమః. సౌందర్యలహరిలోని 3వ శ్లోకము. అవిద్యానామంత స్థిమిరమిహిరద్వీపనగరీ జడానాం చైతన్య స్తబకమకరందశ్రుతిఝరీ దరిద్రాణాం చింతామణి గుణనికా జన్మజలధౌ నిమగ్నానాం దంష్ట్రా మురరిపువరాహస్య భవతి. అవిద్యానామంత స్థిమిరమిహిరద్వీపనగరీ జడానాం చైతన్య స్తబకమకరందశ్రుతిఝరీ దరిద్రాణాం చింతామణి గుణనికా జన్మజలధౌ నిమగ్నానాం దంష్ట్రా మురరిపువరాహస్య భవతి. అవిద్యానామంత స్థిమిరమిహిరద్వీపనగరీ జడానాం చైతన్య స్తబకమకరందశ్రుతిఝరీ దరిద్రాణాం చింతామణి గుణనికా జన్మజలధౌ నిమగ్నానాం దంష్ట్రా మురరిపువరాహస్య భవతి. అవిద్యానామంత స్థిమిరమిహిరద్వీపనగరీ జడానాం చైతన్య స్తబకమకరందశ్రుతిఝరీ దరిద్రాణాం చింతామణి గుణనికా జన్మజలధౌ నిమగ్నానాం దంష్ట్రా మురరిపువరాహస్య భవతి. అవిద్యానామంత స్థిమిరమిహిరద్వీపనగరీ జడానాం చైతన్య స్తబకమకరందశ్రుతిఝరీ దరిద్రాణాం చింతామణి గుణనికా జన్మజలధౌ నిమగ్నానాం దంష్ట్రా మురరిపువరాహస్య భవతి. అవిద్యానామంత స్థిమిరమిహిరద్వీపనగరీ జడానాం చైతన్య స్తబకమకరందశ్రుతిఝరీ దరిద్రాణాం చింతామణి గుణనికా జన్మజలధౌ నిమగ్నానాం దంష్ట్రా మురరిపువరాహస్య భవతి. అవిద్యానామంత స్థిమిరమిహిరద్వీపనగరీ జడానాం చైతన్య స్తబకమకరందశ్రుతిఝరీ దరిద్రాణాం చింతామణి గుణనికా జన్మజలధౌ నిమగ్నానాం దంష్ట్రా మురరిపువరాహస్య భవతి. అవిద్యానామంత స్థిమిరమిహిరద్వీపనగరీ జడానాం చైతన్య స్తబకమకరందశ్రుతిఝరీ దరిద్రాణాం చింతామణి గుణనికా జన్మజలధౌ నిమగ్నానాం దంష్ట్రా మురరిపువరాహస్య భవతి. అవిద్యానామంత స్థిమిరమిహిరద్వీపనగరీ జడానాం చైతన్య స్తబకమకరందశ్రుతిఝరీ దరిద్రాణాం చింతామణి గుణనికా జన్మజలధౌ నిమగ్నానాం దంష్ట్రా మురరిపువరాహస్య భవతి. అవిద్యానామంత స్థిమిరమిహిరద్వీపనగరీ
जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि
गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति
अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य
स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ
निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति।